अस्य साह्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः अस्य साह्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव अस्य साह्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकं नन कार्यमतिक्रमेत् कुरु साचिव्यस्माकं नन कार्यमतिक्रमेत् कर्तव्यम् अकृतं कार्यम् सता मन्युमुदीरयेत् कर्तव्यम् अकृतं कार्यम् सता मन्युमुदीरयेत् कुरु साचिव्यमस्माकं नन कार्यमतिक्रमेत् कर्तव्यम् अकृतं कार्यम् सदा मन्युमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठ तिष्ठ त्वेष कपिस्त्वयि सलिलादूर्ध्वमुत्तिष्ठ तिष्ठ त्वेष कपिस्त्वयि अस्माकम् अतिथिश्चैव पूज्यश्च प्लवताम्बरः अस्माकम् अतिथिश्चैव पूज्यश्च प्लवताम्बरः सलिलादूर्ध्वमुत्तिष्ठ तिष्ठ त्वेष कपिस्त्वयि अस्माकम् अतिथिश्चैव पूज्यश्च प्लवताम्बरः चामीकरमहानाभ देवगन्धर्वसेवित चामीकरमहानाभ देवगन्धर्वसेवित हनुमांस्त्वयि विश्रान्तः ततः शेषं गमिष्यति हनुमांस्त्वयि विश्रान्तः ततः शेषं गमिष्यति चामीकरमहानाभ देवगन्धर्वसेवित हनुमान् स्वयि विश्रान्तः ततः शेषं गमिष्यति काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनम् काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनम् काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनम् श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि श्रमं च प्लवगेन्द्रस्य शमीत्योत्थातुमर्हसि काकुत्स्थस्यानृशंस्यश्च मैथिल्याश्च विवासनम् श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि।